जय जगन्नाथ, हर हर महादेव शंभो। ये बटाश्वत्थ वृक्ष का वैवाहिक कर्म है जो जीवन में बहुत ही सफल लाता है। मनुष्यों का वैवाहिक होता है, परंतु वृक्षों का भी होता है। ओम तद विष्णोः परम पदं सदा पश्यन्ति सूरयः दिवि चक्षुरातं स्वाहा नमो नारायणाय। ओम क्लीं कृष्णाय गोविंदाय गुजन्नारायण गुणादेवाय स्वाहा गुणादेवाय। ओम क्लीं कृष्णाय गोविंदाय गुजन्नारायण गुणादेवाय स्वाहा गुणादेवाय। ओम रगराधिकाय स्वाहा रगराधिकाय। विष्णुं परं पदं स्वापश्यन्ति स्वाहा नारायणाय। ओम अभयम्बिकं बालिके नवानयति दर्शनसा स्वस्ति अश्रोतकपिलवासिनि स्वामी गौतम सुगंधि दृष्टिवर्धनं रूपार्गवन्द्रान्मतिर्मुखिरं नमः शिवाय महादेवाय स्वाहा देवाय। ओम त्र्यंबकं जामये सुगंधि दृष्टिवर्धनं रूपार्गवन्द्रान्मतिर्मुखिरं नमः शिवाय महादेवाय स्वाहा देवाय। ओम त्र्यंबकं जामये सुगंधि दृष्टिवर्धनं रूपार्गवन्द्रान्मतिर्मुखिरं। ओम अभयम्बिकं बालिके नवानयति स्वाहा।